श्रीमती रामानुजाय नमः। शिरस्यञ्जलिमाधाय कैकेयी नन्दिवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं। शिरस्यञ्जलिमाधाय कैकेयी नन्दिवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं। पूजिता मामिका माता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यं यथा त्वम् अददा मम। धुरमेकाकिना न्यस्तां वृषभेन बलीयसा किशोरवद्गुरुं भारं न वोढुमा अहमुत्सहे। वारिवेगेन महता भिन्नसेतुरिवक्षरन् दुर्बन्धनमिदं मन्ये राजच्छिद्रम् असंवृतं। गतिं खरैवाश्वस्य हंसस्येव च वायसः नान्वेतुम् उत्सहे वीर तव मार्गमरिन्दम। यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महानपि दुरारोहो महास्कन्धः प्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेतर्थं यस्य हेतोऽसरोपितः। एषोपमा महाबाहो त्वमर्थं वेत्तुमर्हसि यद्यस्मान् मनुजेन्द्रत्वं भर्ता भृत्यान्नशादिः। जगदभ्याद्याभिषिक्तं त्वाम् अनुपश्यतु राघव प्रतपन्तमिवादित्यं मद्दाह्ने दीप्ततेजसं। तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्वशेष्व च। यावता वर्तते चक्रं यावती च वसुन्धरा तावत् त्वमिह लोकस्य स्वामित्वम् अनुवर्तय। भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे। ततः शत्रुघ्नवचनात् निपुणाश्मश्रुवर्धनाः सुखहस्ताश्रुशीघ्राश्च राघवं पर्यवारयन्। पूर्वन्तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधितजटस्नातश्चित्रमाल्यानुलेपनः महार्हवसनोपेतस्तस्थौ तत्र श्रियाज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव सदा चक्रुर्मनस्विन्यो मनोहरं। ततो वानरपत्नीनां सर्वासामेव शोभनं चकार यत्न्यात् कौसल्या प्रहृष्टा पुत्रवत्सला। तत्र शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्राम रथं सर्वाङ्गशोभनम्। आज्ञर्कामलसङ्काशं दिव्यं दृष्ट्वा रथं स्थितम् आरुरोह महाबाहु रामः परपुरञ्जयः। सुग्रीवो हनुमान् शैव महेन्द्रसदृशद्युति स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतो शुभकुण्डलौ सर्वाभरणजुष्टाश्च ययुस्ताः शुभकुण्डलाः। सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सकाः। अयोध्यायां च सचिवा राज्ञो दशरथस्य च पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत्। अशोको विजयश्चैव सिद्धार्थश्च समाहिताः मन्त्रयन् रामवृद्ध्यर्थं हृद्यर्थं नगरस्य च। सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हत रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्य च पुरोहितः नगरान् निर्ययुस्तूर्णं रामदर्शनबुद्धयः। हरियुक्तं सहस्राक्षो रथमिन्द्र इवानगः प्रययो रथमास्थाय रामो नगरमुत्तमम्।